Mm. नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णुप्रचोदयात् दशकं पदि ध्रुवचरितम् उत्थानपादनृपतेर्मनुनन्दनस्य जाया बभुव सुरुचिर्नितरामभीष्टा अन्या सुनीतिरिति भर्तुरनादृदा सा त्वामेव नित्यमगदि शरणं गदाभूत् अङ्गे पितुः सुरुचिपुत्रकमुत्तमं तं दृष्ट्वा ध्रुवः किल सुनीधिसुदोधिरोषिन् आशिक्षिपे किल शिशु सुतरां सुरुच्या, दु दुस्सन्द्यजा घलु भवद्विमुखैरसूया त्वन्मोहिते पितरि पश्यति दारवश्ये दूरं दुरुक्तिनिहदः सगदो निजाम्बाम् सापि स्वकर्मगतिसुन्दरणाय पुंसां त्वत्पादमेव शरणं शिशवेशंसा आगर्ण्य सोऽपि भवदर्चननिश्चिदात्मा मानिरेत्य नगरात् किल पञ्चवर्षः संदृष्टनारदनिवेदितमन्द्रमार्गस्त्वामारराध तबसा मधुकाननान्दे ताते विषण्णहृदये नगरीं गतेन श्रीनारदेन परिसान्द्वितचित्तवृत्तौ बालस्त्वदर्पितमनाः क्रमवर्धितेन निन्ये कठोरतपसा किल पञ्चमासान् तावत्तबोबलनिरुच्छ्वसिते दिगन्धे देवार्थिदस्त्वमुदयत्करुणा प्रचेता त्वद्रूपचिद्रसनिमदे पुरस्तादाविर्बभूविध विभो गरुडाधिरूढः त्वद्दर्शनप्रमदभारतरङ्गितं तं दृग्भ्यां निमग्नमिव रूपरसायनेते तुष्टुषमाणमवगम्य कपोलदेशे संस्पृष्टवानसि दरेण तदादरेण तावद्विबोधविमलं प्रणुबन्दमेन माभाषधास्त्वमवगम्य भावं राज्यं चिरं समनुभूय भजस्व भूयः सर्वोत्तरं ध्रुवं पदं विनिवृत्तिहीनम् इत्युचुषि त्वयि गदे नृपनन्दनोऽसवानन्दिताखिलजनो नगरीमुपेतः रेमे चिरं भवदनुग्रहपूर्णकामस्तातेगते च वनमादृतराज्यभारः यक्षेण देवनिहते पुनरुत्तमेऽस्मि यक्षै स युद्धनिरतो विरतो मनूक्त्या शान्त्या प्रसन्नहृदया त्वद्भक्तिमेव सुदृढामवृणोन्महात्मा अन्दे भवत्पुरुषनीतविमानयातो मात्रा समं ध्रुवपदे मुदितोऽयमास्ते एवं स्वभृत्यजनपालनलोलधिस्त्वं वातालयाधिप 你准听，妈妈没有看。